हरे कृष्ण श्री आदिशङ्कराचार्य विरचितमय श्रीताशास्त्रमवाप्नोति गीता गीता भयशोकादिवर्जितः गीताध्ययनशीलस्य प्राणायामपरस्य च पापानी सन्ति जलस्नानं दिने दिने सकृद्गीताम्भसि स्नानं संसारमलनाशनं गीतासु गीता कर्तव्या किमन्यैः शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्माद्विनिसृता भारतामृत सर्वस्वं विष्णोर्वक्त्राद्विनिसृतम् गीता गङ्गोदक जन्मान विद्यते सर्वो पणिष दोगवो दग्ध गोपाल नंदनह पार्थो वत्स भोक्ता दुग्धं गीता अमृतं महा एकं शास्त्रं देवकी पुत्र गीतां एको देवो देवकी पुत्र एव एको मंत्रस्य न Túi.